श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री पादुका सहस्रम प्रभाव पत्तदिः तृतीया। बलिमतन विहारात् वर्धमानस्य विष्णोः अखिलमतिपदद्भिर्विक्रमैरप्रमेयः अवधिमनदि गच्छन् पावराशिर्मदीयः समजनिपदरक्षे सावद् स्वन्महिम्ना तटभुवि यमुनायास्तस्तुषीयन्निवेशात् वहति निगमशाखा वैभवं नीपशाखा पदकमलमिदं तत् पादुके रङ्गभर्तुः त्वयि भजति विभूतिं पश्य शाखानुशाखां शिरसि विनिहितायां भक्तिनम्रे भवत्यां सपदि तनुभृतस्ताम् उन्नतिं प्राप्नुवन्ति मधुरिपुपदरक्षे यद्वशेनैव तेषाम् अनितरसुलभं तद् धाम हस्तापचेयम् सकृदपि भुवनेऽस्मिन् शार्ङ्गिनः पादुके त्वाम् उपनिषद् अनुकल्पैर् उत्तमाङ्गैर्ददानाः नरकमिव महान्तो नागमुल्लङ्घयन्तः परिषदि निविशन्ते प्राक्तनानां गुरूणां शमदमगुणदान्तो दन्तवैदेशिकानां शरणमशरणानां मादृशां माधवस्य पदकमलमिदं ते पादुके रक्ष्यमासीत् अनुदय निधनानाम् आगमानां निधानम् परिचितपदपद्मां पादुके रङ्गिनस्त्वां त्रिभुवनमहनीयां सादरं धारयन्तः निजशिरसि निलीनं देवि मन्दारमाल्यं निगमपरिमलैस्ते वासयन्तीव देवाः कनकसरिदनूपे कल्पवृक्षस्य भूष्णोः पदकिसलयलग्ना पादुके मञ्जरी त्वम् परिणतिमधुराणां यापलानां सवित्री वहसि निगमबृन्दै सम्पदं षट्पदानां परिकलयसि चेन्मां पद्मवासा निषेव्ये पदकमलयुगे त्वं पादुके रङ्गभर्तुः अविदितनिगमानां नूनमस्मादृशानाम् अघटितघटनीते शक्तिराविष्कृता स्यात् श्रुतिशतशिरश्चूटा पीडे निपीडयितुं शमे दुरितसरितामोगानेतान् अमोघविसर्पिणः क्रमपरिणमद्वेदश्रेणी शिखामणिघट्टनाम् असृणिततले रङ्गक्षोनिभृतो मणिपादुके जगज्जनन रक्षणक्षपणसङ्गिनो रङ्गिनः पवित्रतममाद्रिये भगवदः पदत्रद्वयं शिवत्वकरणक्षमत्रिविध त्रिदिव सिन्धु सम्बन्धिनं प्रदाव्यच्छरणं निजं प्रणिदताति यत्र प्रभुः यदद्वरभुजां शिरपदयुगं च रङ्गेक्षितुः दृढं घटयितुं शमं भवति शेषशेषित्वतः शिरस्त्रिम् इदम् अस्तु मे दुरितसिन्धुमुष्टिन्दयम् कदत्वविहति क्षमं किमपि तत्पदत्रत्वयम् समुक्षिपति शेतसि स्थिरनिवेशिता तावकी मुकुन्दमणिपादुके मुहुरुपासना वासना उदर्कपरिकर्कशान् उपरि पर्वणा कर्वितान् अनर्थशतगर्भितान् अमरशम्बली विभ्रमान्
विगाहन्दे रङ्गक्षितिपतिपदत्रायिणी सकृद् वहन्तस्त्वाम् अन्तर्विनिहित कुचेलव्यतिकराः मदोद्धामस्तम्भे रमकरटनिर्यन्मधुजरी परिवाह प्रेङ्गद्भ्रमरमुकाराम् अङ्गनभुवम् अधिदैवतमापत्सु कल्पेषु अधिकारं भजतां पितामहानाम् अभिरक्षतु रङ्गभर्तुरेषा करुणा काचन पादुकामयी नः ध्रुवमिन्द्रियनागशृङ्गला वा निरयद्वारनिवारणार्गला वा अनपायपदातिरोहिणी वा मम रङ्गेश विहार पादुके त्वं शरणागतसार्थवाहशीलां श्रुतिसीमन्तपदप्रसादनार्हाम् अधिरङ्गम् उपास्महे मुरारेर्महनीयां तपनीय पादुके त्वाम् इह ये भगवतीं भजन्ति भक्त्या कृतिनः केशव पादुके नियुक्ताः कथयाम्ब तिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषाम् मधुवैरिपरिग्रहेषु नित्यं शमया त्वं मणिपादुके समेता तदपि शमसेन किं परेषां त्रिदशाधीश्वर शेखरे निवेशम् द्वितयं प्रतियन्ति रङ्गभर्तुः कतिचित् काञ्चन पादुके शरण्यम् अभियान्वितं मग्रिमं करं वा भवती शेखरितं पदाम्बुजं वा भरदास्वसनेषु पादशब्दं वसुधास्तोत्र समुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्वं नियतं रामपदाद भिन्नभूमा मकुटेषु निविश्य दिक्पतीनां पदमेव प्रतिपद्य दैत्यहन्तुः परिरक्षसि पादुके पदं त्वं क्वनु भिद्येत गरीयसां प्रभावः जगताम् अभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः युवयो परिकर्म कोटिलग्नं चरणद्वन्द्वम् अवैमि रङ्गभर्तुः पदरक्षिणि वत्सलानि कामं रघुवीरस्य पदाम्बुजादपि त्वं यदसौ भरतस्त्वयांशवत्वान् न पुनस्तादृशम् अन्वभूत् वियोगम् अभिगम्य मुकुन्द पादुके त्वाम् अपनीता तपवारणैशिरोभिः हरितां पतयो दुरापमन्यैर् अनगच्छाय मवाप्नुवन्ति भोगम् अपहाय सितानुपायान् अरविन्देक्षण पादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिं त्वदसाधारण भोगसाभिलाषाः।